Keep your spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Om. Om. ॐ गणानां त्वा गणपतिगुं हवामहे कविं कविनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पतः न शृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणपतये नमः। सरस्वत्यै नमो नित्यं भद्रकाल्यै नमो नमः। वेदान्त विद्यास्थानेभ्य एव च ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये। पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटम् नानाख्यानककेसरं हरिकथा सम्बोधना बोधितम् लोके सज्जन षट्पदैरहरहः पेपीयमानं मुदा भूयाद् भारत पङ्कजं कलिमलप्रध्वंसि न श्रेयसे। धर्मशास्त्रमिदं पुण्यम् अर्थशास्त्रमिदं परम् मोक्षशास्त्रमिदं प्रोक्तम् व्यासेनामितबुद्धिना भारतं सर्वशास्त्राणाम् उत्तमं भरतर्षभ सम्प्रत्याचक्ष्यते चेदम् तथा श्रोष्यन्ति चापरे। Pranams to the Lord. Pranams to all the Mahatmas in tonight's Mahabharat session. We are in Adi Parva itself. We have finished first 21 chapters. Today we have to start from the 22nd chapter. Those who have the book, it is on page number 829. Those who want to volunteer, please raise your hands. Haridama, let's start with you. So, chapter 29, Astika Parva is continued, Seeing of Ocean. Sautiruvacha Nagasha संविदं कृत्वा कर्तव्यमिति तद्वचः निस्नेहा वैदहेन्माता असम्प्राप्तमनोरथा नागाश्च संविदं कृत्वा सौतिरुवाच नागाश्च संविदं कृत्वा कर्तव्यमिति तद्वचः निस्नेहा वैदहेन्माता असम्प्राप्तमनोरथा. Sauti said, the Nagas, after a consultation, came to the conclusion that they should obey their mother's command. For if her wish was not gratified, she, abandoning her love towards them, would burn them all.
सौतिरुवाच नागाश्च संविदं कृत्वा कर्तव्यमिति तद्वचः निस्नेहा वैदहेन्माता असम्प्राप्तमनोरथा प्रसन्ना मोक्षयेदस्मान् न एण्डिङ्ग् प्रसन्ना मोक्षये तस्मान् मोक्षयेदस्मान् तस्माच्छापाच्च भामिनी तस्माच्छापाच्च भामिनी कृष्णं पुच्छं करिष्यामः कृष्णं पुच्छं करिष्यामः कृष्णं पुच्छं करिष्यामः उरगस्य न संशयः दुरगस्य न संशयः प्रसन्ना मोक्षये तस्मात् No, no, no. No, तस्माच्छाप no, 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 no. Not tasman. Mokshaye dasman. Asman it is, not tasman. प्रसन्ना मोक्षये तस्मात् करेक्ट ना Correct. प्रसन्ना मोक्षये तस्माच्छापाच्च भामिनी Ariyo. Am I audible? now you are audible. Okay. My whole screen had shut down. I had to re-log in again. Could you read that? I didn't hear your read. तस्माच्छापाच्च भामिनी कृष्णं पुच्छं करिष्यामः दुरगस्य च न संशयः Did you hear, ma'am? Yes, I heard from the second part onwards. So I don't know. Today nothing, no reason. If she was gratified, she might free them from the curse, they said. We shall undoubtedly make the horse's hair black. It's spotlighted you, where did we go? प्रसन्ना मोक्षयेदस्मान् तस्माच्छापाच्च भामिनी कृष्णं पुच्छं करिष्यामः तुरगस्य न संशयः तथा हि गत्वा ते तस्य पुच्छे बाला इति स्मृताः पुच्छेवाला इति स्मृताः एतस्मिन्नन्तरे ते तु एतस्मिन्नन्तरे ते तु सपत्न्यौ पणिते तदा सपत्न्यौ पणिते तदा तथा हि गत्वा ते तस्य पुच्छेवाला इति स्मृताः एतस्मिन्नन्तरे ते तु सपत्न्यौ पणिते तदा. It is said that they then went and became hairs on the tail of the horse Ucheshrava. In the meantime, the two co-wives laid the wager. तथा हि गत्वा ते तस्य पुच्छे वाला इति स्मृताः एतस्मिन्नन्तरे ते तु सपत्न्यौ पणिते तदा ततस्ते पणितं कृत्वा भगिन्यौ द्विजसत्तमा भगिन्यौ द्विजसत्तम जग्मतुः परया प्रीत्या जग्मतुः परया प्रीत्या परं पारं महोदधेः परं पारं महोदधेः ततस्ते पणितं कृत्वा भगिन्यौ द्विजसत्तम
तम जग्मतुः परया प्रिया परं महोदधेः. Now I don't know whether it's only my connection or even your connection is a problematic. Our connection. Your connection is not good. And having laid the wager, O best of Brahmanas, the two sisters proceeded in great delight to the other side of great ocean. ततस्ते पनितं कृत्वा भगिन्यौ द्विजसत्तमा जग्मतुः परया प्रीत्या परं पारं महोदधेः कद्रूश्च विनता चैव. You can unmute. कद्रूश्च विनता चैव दाक्षायण्यौ विहाय सा दाक्षायण्यौ विहाय सा आलोकयन्त्यावक्षोभ्यम् आलोकयन्त्या वक्षोभ्यम् समुद्रन्निधिमम्भसा. समुद्रन्निधिमम्भसा कद्रूश्च विनता चैव दाक्षायण्यौ विहाय सा आलोकयन्त्या वक्षोभ्यम् समुद्रन्निधिमम्भसाम्. Kadru and Vinata, the daughters of Daksha, saw on their way the ocean, incapable of being easily disturbed. Kadrusha Vinata Chaiva Dakshayanyau Vihaya Sa Alokayantya Vakshobhyam Samudran Nidhimambhasam Vayunativa Sahasa वायुनातीव सहसा Shobhyamanam Mahaswanam क्षोभ्यमाणम् महास्वनम् Timingila Samakirnam तिमिङ्गिलसमाकीर्णम् Makarairavrutam Tatha. मकरैरावृतम् तथा वायुनातीव सहसा क्षोभ्यमाणम् महास्वनम् तिमिङ्गिलसमाकीर्णम् मकरैरावृतम् तथा. But greatly agitated all on a sudden by the wind, it was terribly roaring, full of timingilas and makaras. Vayunativa sahasa kshobhyamanam mahaswanam timingila samakirnam makarairavrtam tatha sanyutam bahusahasraihi. संयुतं बहुसाहस्रैः सत्वैर्नानाविधैरपि सत्त्वैर्नानाविधैरपि घोरैर्घोरमनाधृष्यम् घोरैर्घोरमनाधृष्यम् गम्भीरमतिभैरवम् गम्भीरमतिभैरवम् संयुतं बहुसाहस्रैः सत्त्वैर्नानाविधैरपि घोरैर्घोरमनाधृष्यम् गम्भीरमतिभैरवम्. Many thousands of other creatures of various forms. It was frightful with the presence of horrible monsters. It was inaccessible, fearful, and terrible. संयुतं बहुसाहस्रैः सत्वैर्नानाविधैरपि घोरैर्घोरमनाधृष्यम् गम्भीरमतिभैरवम् आकरं सर्वरत्नानाम् आकरं सर्वरत्नानाम् आलयं वरुणस्य च आलयं वरुणस्य च नागानामालयं चापि नागानामालयं चापि सुरम्यं सरितां पतिम् सुरम्यं सरितां पतिम् आकरं सर्वरत्नानाम् आलयं वरुणस्य च नागानामालयं चापि सुरम्यं सरितं पतिं सुरम्यं सरितां पतिम्. सरितां पतिम्.
The mine of all gems, the home of Varuna, the beautiful habitation of the Nagas, the lord of rivers. It's continuing what is all there. Akaram sarvaratnanam alayam varunasya cha naganam alayam chapi suramyam saritam patim patalajvalanavasam पातालज्वलनावासम् असुराणां तथालयम् असुराणां तथालयम् भयङ्कराणां सत्त्वानां भयङ्कराणां सत्त्वानां वयसो निधिमव्ययम् पयसो निधिमव्ययम् पातालज्वलनावासम् असुराणां तथालयम् भयङ्कराणां सत्त्वानां पयसो निधिमव्ययम्. The abode of subterranean fire, the home of the Asuras, and many fearful creatures, the reservoir of waters, continues, Patalajvalanavasam Asuranam Tathalayam Bhayankaraణam Sattvanam Payaso Nidhimavyayam Shubhram Divyamamartyanam शुभ्रं दिव्यममर्त्यानाम् Amrutasyaakaram Param अमृतस्याकरं परम् अप्रमेयमचिन्त्यं च अप्रमेयमचिन्त्यं च पुण्यजलसम्मितम् सुपुण्यजलसम्मितम् शुभ्रं दिव्यममर्त्यानाम् अमृतस्याकरं परम् अप्रमेयमचिन्त्यं च सुपुण्यजलसम्मितम्. was holy, the great receptacle of the ambrosia of the celestials, immeasurable and inconceivable, full of holy waters. Shubhram divyamamartyanam amrutasyaakaram param aprameyamacintyam cha supunyajalasammitam mahanadibhirbahvibhiः महानदीभिर्बह्वीभिः तत्र तत्र सहस्रशः तत्र सहस्रशः आपूर्यमाणमत्यर्थम् आपूर्यमाणमत्यर्थम् नृत्यन्तमिव चोर्मिभिः नृत्यन्तमिव चोर्मिभिः महानदीभिर्बह्वीभिः तत्र सहस्रशः आपूर्यमाणमत्यर्थम् नृत्यन्तमिव चोर्मिभिः. Mahanadi bhir bhavi. So you missed all the dirghas. That's why the tune in the first pada you were not getting it. Never mind. No, it's okay. Filled with many thousands of great rivers and thus disturbed, dancing with its waves. Mahanadi bhir bhavi tatra tatra sahasrashaha आपूर्यमानमत्यर्थम् नृत्यन्तमिव चोर्मिभिः इत्येवं तरलतरोर्मि सङ्कुलन्ते इत्येवं तरलतरोर्मि सङ्कुलन्ते तरलतोर्मि इत्येवं तरलतरोर्मि सङ्कुलन्ते गम्भीरं विकसितमम्बरप्रकाशम् गम्भीरं विकसितमम्बरप्रकाशम् पातालज्वलनशिखाविदीपिताङ्गम् पादालज्वलनशिखाविदीपिताङ्गम् गर्जन्तन्द्रुतमभिजग्मतुस्ततस्ते गर्जन्तं द्रुतमभिजग्मतुस्ततस्ते इत्येवं तरलतरोर्मि सङ्कुलन्ते गम्भीरं विकसितमम्बरप्रकाशम् पादालज्वलनशिखाविदीपिताङ्गम् गर्जन्तं द्रुतमभिजग्मतुस्ततस्ते
गर्जन्तं द्रुतमभिजग्मतुस्ततस्ते Jagmatustatasthe. Thank you, Lalitama. Such was the ocean full of liquid waves. It was vast as the sky, deep, lighted with the flames of subterranean fire, roaring. They, the sisters, passed quickly over it. इत्येवन्तरलतरोर्निसङ्कुलन्ते गम्भीरं विकसितमम्बरप्रकाशम् पातालज्वलनशिखाविदीपिताङ्गम् गर्जन्तं द्रुतमभिजग्मतुस्ततस्ते. Radha Krishnan ji. So we continue. Astika Parva, chapter 23. Now the comes story of Garuda. Sautiruvacha. Sautiruvacha Tam samudramatikrmya. tam samudramadikramya Kadrurvinataya saha. kadrurvinataya saha Nyapatatturagabhyashe. nyapadatturagabhyashe Nachiradivaशीघ्रगा. nachiradivaशीघ्रगा Sautiruvacha tam samudramadikkramya kadrurvinataya saha nyapadatturagabhyashe nachiradivaशीघ्रगा. So he said, Kadru, of swift speed, accompanied by Vinata, having crossed the ocean, very soon came to the horse. Sautiruvacha tam samudramatikkramya kadrurvinataya saha nyapatatturagabhyashe nachiradivaशीघ्रगा tataste hayashreshtham. तदस्ते तं हयश्रेष्ठम् ददृशा ते महाजवम् ददृशादे महाजवम् शशाङ्ककिरणप्रख्यम् शशाङ्गकिरणप्रख्यम् कालवालमुभे तदा कालवालमुभे तदा तदस्ते तं हयश्रेष्ठम् ददृशादे महाजवम् शशाङ्गकिरणाप्रख्यम् कालवालमुभे तदा. Then they then saw that swift and the best of the horses, as white as the rays of the moon, but with black hairs in the tail. Tataste tam hayashreshtham dadrishate mahajavam shashanka kirana prakhyam kalabalamubhe tada nishamya cha bahun valan. निशम्य च बहून् बालान् कृष्णान् पुच्छसमाश्रितान् कृष्णान् पुच्छसमाश्रितान् विषण्णरूपां विनताम् विषण्णरूपां विनताम् कद्रूर्दास्येऽन्ययोजयत् कद्रूर्दास्येऽन्ययोजयत् निशम्य च बहून् बालान् कृष्णान् पुच्छसमाश्रितान् विषण्णरूपां विनताम् कद्रूर्दास्येऽन्ययोजयत्. Seeing many black hairs in the tail, Kadru put much dejected Vinata into slavery. Nishamya cha bahun valan Krishnan puच्छसमाश्रितान् विषण्णरूपां विनताम् कद्रूर्दास्येऽन्ययोजयत् ततः सा विनता तस्मिन् पणितेन पराजिता अभवद्दुःखसन्तप्ता दासीभावं समास्थिता ततः सा विनता तस्मिन् पणितेन पराजिता अभवद्दुःखसन्तप्ता दासीभावं समास्थिता. Thus
Having lost wager, Vinata became a slave and became exceedingly sad. ततः सा विनता तस्मिन् पणितेन पराजिता अभवत् दुःखसन्तप्ता दासी भावं समास्थिता एतस्मिन्नन्तरे चापि एतस्मिन्नन्तरे चापि गरुडः काल आगते गरुडः काल आगते विना मात्रा महातेजा विना मात्रा महातेजा विदार्याण्डमजायत विदार्याण्डमजायत एतस्मिन्नन्तरे चापि गरुडः काल आगते विना मात्रा महातेजा विदार्याण्डम् अजायत. Meanwhile, when the time came, Garuda of great splendor came out bursting the egg without the help of his mother. एतस्मिन्नन्तरे चापि गरुडः काल आगते विना मात्रा महातेजा विदार्याण्डमजायत महासत्त्वबलोपेतः महासत्त्वबलोपेतः सर्वाविद्योतयन् दिशः सर्वाविद्योदयन् दिशः कामरूपः कामगमः कामरूपः कामगमः कामवीर्यो विहङ्गमः कामवीर्यो विहङ्गमः महासत्त्वबलोपेत सर्वाविद्योदयन् दिशः कामरूपः कामगमः कामवीर्यो विहङ्गमः. Bhalopetah Visarga. He enkindled all the points of the universe. He was the bird endowed with strength, capable of assuming any form at will, of going everywhere at will, and calling any amount of energy to action at will. Mahasattva balopetah sarva vidyotayam dishaha kamarupah kamagamaha कामवीर्यो विहङ्गमः अग्निराशिरिवोद्भासम् अग्निराशिरिवोद्भासम् भासन् भासन् अग्निराशिरिवोद्भासन् समिद्धोति भयङ्करः समिद्धोति भयङ्करः विद्युदविस्पष्टपिङ्गाक्षः विद्युदविस्पष्टपिङ्गाक्षः युगान्ताग्निसमप्रभः युगान्ताग्निसमप्रभः अग्निराशिरिवोद्भासन् समिद्धोति भयङ्करः विद्युदविस्पष्टपिङ्गाक्षः युगान्ताग्निसमप्रभः. He looked terrible, like a heap of blazing fire, of luster equal to that of the fire at the end of Yuga. His eyes were bright like the flash of lightning. Agnirashirivodbhasan samiddhoti bhayankaraha vidyudavispashtapingakshaha युगान्ताग्निसमप्रभः प्रवृद्धः सहसा पक्षी प्रवृद्धः सहसा पक्षी महाकायो न भोगतः महाकायो न भोगतः घोरो घोरस्वनो रौद्रः घोरो घोरस्वनो रौद्रः वह्निरौर्व इवापरः वह्निरौर्व इवापरः प्रवृद्धः सहसा पक्षी महाकायो न भोगतः घोरो घोरस्वनो रौद्रः वह्निरौर्व इवापरः. As soon as he was born, the huge bird, increasing his body, rose to the sky, fearfully roaring like a second ocean fire.
प्रवृद्धः सहसा पक्षी महाकायो नभो गतः घोरो घोरस्वनो रौद्रः वह्निरौर्व इवापरः तं दृष्ट्वा शरणं जग्मुः तं दृष्ट्वा शरणं जग्मुः देवाः सर्वे विभावसुम् देवाः सर्वे विभावसुम् प्रणिपत्या ब्रुवंश्चैनम् प्रणिपत्या ब्रुवंश्चैनम् आसीनं विश्वरूपिणम् आसीनं विश्वरूपिणं तं दृष्ट्वा शरणं जग्मुः देवाः सर्वे विभावसुम् प्रणिपत्या ब्रुवंश्चैनम् आसीनं विश्वरूपिणम्. All the celestials, seeing him, sought the protection of Vibhavasu, Agni. They bowed down to that deity of universal form who was seated on his seat and addressed him thus. Tandrishtva sharanam jagmuhu deva sarve vibhavasum pranipatya bruvamschainam asinam vishwarupinam agne matvam pravardhishtaha. अग्ने मा त्वं प्रवर्धिष्ठाः कच्चिन्नो न दिधक्षसि कच्चिन्नो न दिधक्षसि असौ हि राशिः सुमहान् असौ हि राशिः सुमहान् समिद्धस्तव सर्पति समिद्धस्तव सर्पति अग्ने मा त्वं प्रवर्धिष्ठाः कच्चिन्नो न दिधक्षसि असौ हि राशिः सुमहान् अमिद्धस्तव सर्पति समिद्ध असौ हि राशिः सुमहान् समिद्धस्तव सर्पति. O Agni, do not extend your body. Have you resolved to consume us? Lo, the huge heap of your flames is spreading wide. Agne matvam pravardhishtaha kachinno nadidhakshasi asau hi rashis sumahan samiddhastava sarpati. Agniruvacha naitadevam yatha yuyam नैददेवं यथा यूयम् मन्यध्वम् असुरार्दनाः मन्यध्वम् असुरार्दनाः गरुडो बलवानेशः गरुडो बलवानेशः मम तुल्यश्च तेजसा मम तुल्यश्च तेजसा अग्निरुवाच मम तुल्यश्च तेजसा. Agni said, O persecutors of the Asuras, it is not as you think. It is mighty Garuda, equal to me in splendor. Agniruvacha naitadevam yatha yuyam manyadhvam asuraardanaha garudo balavaneshaha mama tulyascha tejasa jatah paramatejasvi जातः परमतेजस्वी विनतानन्दवर्धनः विनतानन्दवर्धनः तेजो राशिमिमं दृष्ट्वा तेजोराशिमिमं दृष्ट्वा युष्मान्मोहः समाविशत् युष्मान्मोहः समाविशत्. जातः परमतेजस्वी विनतानन्दवर्धनः तेजोराशिमिमं दृष्ट्वा युष्मान्मोहः समाविशत्. He is born endued with great energy to promote the joy of Vinata. Seeing this heap of effulgence, this delusion has come in you.
जातः परमतेजस्वी विनतानन्दवर्धनः तेजो राशिमिमं दृष्ट्वा युष्मान् मोहः समाविशत् नागक्षयकरश्चैव नागक्षयकरश्चैव काश्यपेयो महाबलः काश्यपेयो महाबलः देवानां च हिते युक्तः देवानां च हिते युक्तः त्वहितौ दैत्यरक्षसाम् वहितौ दैत्यरक्षसां नाग त्वहितौ not वहितो त्वहितौ no, sorry. देवानां च हिते युक्तः त्वहितौ दैत्यरक्षसां or नागक्षय 1 minute, let me see if we can break it like this. Devanam cha hite yuktastu tvahitau daitya rakshasa. I'll just count. Give me a minute. 1, 2, 3, 4, 5, 6, 7, 8. Oh, yukta is 8, so we cannot. 1, 2, 3, 4, 5, 6. 1, 2, 3, 4, 5, 6, 7, 8. No, we have to spread, cut it as yukta and tvahito. नागक्षयकरश्चैव काश्यपेयो महाबलः देवानां च हिते युक्तः त्वहितौ दैत्यरक्षसाम् So it is hite for devanam cha hite and ahite for daitya rakshasa. It is like that. He is the mighty son of Kashyapa. He is the destroyer of the Nagas, the enemy of the Daityas and Rakshasas. He is ever engaged to do good to the celestials. Nagakshayakarashchaiva Kashyapeyo Mahabalaha Devanam cha hite yuktaha Tvahitau Daitya Rakshasam Nabhih Karya Kathan Chatra. न विफ्कार्या कदञ्चात्र पश्यध्वं सहिता मम पश्यत्वं सहिता मम एवं मुक्तास्तदा गत्वा एवं मुक्तास्तदा गत्वा गरुडं वाग्भिरस्तुवन् गरुड ते दुरादभ्युपेत्यैनम् वाग्भिरस्तुवन् ते दुरादभ्युपेत्यैनम् ते दूरादभ्युपेतैनम् देवासर्षिगणास्तदा देवासर्षिगणास्तदा न विह्कार्या कदञ्चात्र पश्यध्वं सहिता मम एवमुक्तास्तदा गत्वा गरुडं वाग्मिरस्तुवन् ते दूरादभ्युपेतैनम् Yeah, did you hear? You say te durat from there. Can you say? I was disconnected. ते दूरादभ्युपेतैनम् देवासर्षिगणास्तदा Thank you, Radha Krishnanji. Don't be afraid in the least. Come with me and see him. Thus asked the celestial, went with the rishis towards Garuda, and from a distance addressed him thus. Nabhih karya kathan chatra पश्यध्वं सहिता मम एवमुक्तास्तदा गत्वा गरुडं वाग्भिरस्तुवन् ते दूरादभ्युपेत्यैनं देवासर्षिगणास्तदा.
सचिव जी। देवाऊचुः देवा ऊचुः त्वं ऋषिस्त्वं महाभागः त्वं ऋषिस्त्वं महाभागः त्वं देवः पतगेश्वरः त्वं देवः पतगेश्वरः त्वं प्रभुस्तपनः सूर्यः त्वं प्रभुस्तपनः सूर्यः परमेष्ठी प्रजापतिः परमेष्ठी प्रजापतिः देवाऊचुः त्वं ऋषिस्त्वं महाभागः त्वं देवः पतगेश्वरः त्वं प्रभुस्तपनः सूर्यः परमेष्ठी प्रजापतिः। O Lord of birds, you are a rishi. You are the partaker of the largest portion of the sacrifice. You are deity. You are Lord of the birds. You are the son of hot rays. You are Parameshti. You are Prajapati. देवाऊचुः त्वं ऋषिस्त्वं महाभागः त्वं देवः पतगेश्वरः त्वं प्रभुस्तपनः सूर्यः परमेष्ठी प्रजापतिः त्वमिन्द्रस्त्वं हयमुखः त्वमिन्द्रस्त्वं हयमुखः त्वं शर्वस्त्वं जगत्पतिः त्वं शर्वस्त्वं जगत्पतिः त्वं मुखं पद्मजो विप्रः त्वं मुखं पद्मजो विप्रः त्वमग्निः पवनस्तथा त्वमग्निः पवनस्तथा त्वमिन्द्रस्त्वं हयमुखः त्वं शर्वस्त्वं जगत्पतिः त्वं मुखं पद्मजो विप्रः त्वमग्निः पवनस्तथा। You are Indra. You are steed-necked Vishnu. You are Shiva. You are the Lord of the universe. You are the principal. You are Brahma and Brahmanas. You are Agni. You are the wind. Tvam Indrasvam Hayamukhaha. Tvam Sharvastvam Jagatpatihi. Tvam Mukham Padmajo Vipraha. Tvam Agnis Pavanastatha. Tvam Hidhata Vidhata Cha. त्वं हि धाता विधाता च त्वं विष्णुः सुरसत्तमः त्वं विष्णुः सुरसत्तमः त्वं महानभिभूषस्व त्वं महानभिभूषस्व अमृतं त्वं महद्यशः अमृतं त्वं महद्यशः त्वं प्रभास्त्वमभिप्रेतम् त्वं प्रभास्त्वमभिप्रेतम् त्वं नस्त्राणमनुत्तमम् त्वं नस्त्राणमनुत्तमम् त्वं हि धाता विधाता च त्वं विष्णुः सुरसत्तमः त्वं महानभिभूषस्व अमृतं त्वं महद्यशः त्वं प्रभास्त्वमभिप्रेतं त्वं प्रभास्त्वमभिप्रेतं त्वं नस्त्राणमनुत्तमम्। You are Dhata and Vidhata. You are Vishnu, the best of celestials. You are great truth. You are fearless. You are ever unchanged. You are great glory. You are the energy of the sun. You are the intellectual function. You are our great protector. Tvam hi dhata vidhata cha, tvam Vishnu surasattamah, tvam mahanabhibhushashvat, amrutam tvam mahadyashaha, त्वं प्रभास्त्वमभिप्रेतं त्वं नस्त्राणमनुत्तमं बलोर्मिमांसाधुरदीनसत्त्वः बलोरमीमांसाधुरदीनसत्त्वः बलोर्मीमांसाधुरदीनसत्त्वः समृद्धिमान् दुर्विषहस्त्वमेव समृद्धिमान् दुर्विषः सत्त्वमेव सत्त्व विषहस्त्वमेव समृद्धिमान् दुर्विषहस्त्वमेव
दुर्विषहस्त्वमेव. दुर्विषहस्त्वमेव. Correct. त्वत्तः सर्वमहीनकीर्ते. त्वत्तःश्रितं सर्वमहीनकीर्ते. ह्यनागतं चोपगतं च सर्वं. ह्यनागतं चोपगतं च सर्वं. त्वमुत्तमः सर्वमिदं चराचरम्. त्वमुत्तमं सर्वमिदं उत्तमः चराचरम्. विसर्ग. त्वमुत्तमः सर्वमिदं चराचरम्. गभस्तिभिर्भानुरिवावभाससे. गभस्तिभिर्भानुरिवावभाससे. बलोर्मिमांसाधुरदीनसत्त्वः समृद्धिमान् दुर्विषहस्त्वमेव. त्वतःश्रितं सर्वमहीनकीर्ते. ह्यनागतं चोपगतं च सर्वं. त्वमुत्तमः सर्वमिदं चराचरम्. गभस्तिभिर्भानुरिवावभाससे. गभस्तिभिः भानुः इव अवभाससे. गभस्तिभिर्भानुरिवावभाससे. गभस्तिभिर्भानुरिवावभाससे. From you have emanated all things. You are the doer of excellent acts. You are all that has not been and all that has been. You are pure knowledge. You display as sun by his rays this animate and inanimate universe. Oh, before that, you are the ocean of strength. You are purity. You are beyond the attributes and darkness. You are the possessor of all wealth. You are unconquerable. बलोर्मिमांसाधुरदीनसत्त्वः समृद्धिमान् दुर्विषहस्त्वमेव. त्वत्तःश्रुतं सर्वमहीनकीर्ते. ह्यनागतं चोपगतं च सर्वं. त्वमुत्तमः सर्वमिदं चराचरम्. त्वमुत्तमः सर्वमिदं चराचरम्. गभस्तिभिर्भानुरिवावभाससे. समाक्षिपन् भानुमतः प्रभामुहुः. समाक्षिपन् भानुमतः प्रभामुहुः. त्वमन्तकः सर्वमिदं ध्रुवा ध्रुवम्. त्वमन्तकः सर्वमिदं ध्रुवा ध्रुवम्. दिवाकरः परिकुपितो यथा दहेत्. दिवाकरः परिकुपितो यथा दहेत्. प्रजास्तथा दहसि हुताशनप्रभः. प्रजास्तथा दहसि हुताशनप्रभः. समाक्षिपन् भानुमतः प्रभामुहुः. त्वमन्तकः सर्वमिदं ध्रुवा ध्रुवम्. दिवाकरः परिकुपितो यथा दहेत्. प्रजास्तथा दहसि हुताशनप्रभः. Darkening the splendor of the sun, you become the destroyer of all. You are all that is perishable and all that is imperishable. O deity, with the splendor of fire, you consume all as sun in his anger burns all creatures. Samakshipan bhanumatah prabhamuhu त्वमन्तकः सर्वमिदं ध्रुवा ध्रुवम्. दिवाकरः परिकुपितो यथा दहेत्. प्रजास्तथा दहसि हुताशनप्रभः. भयङ्करः प्रलय इवाग्निरुत्थितः. भयङ्करः प्रलय इवाग्निरुत्थितः. विनाशयन् युगपरिवर्तनान्तकृत्. विनाशयन् युगपरिवर्तनान्तकृत्. खगेश्वरं शरणमुपागता वयम्. खगेश्वरं शरणमुपागता वयम्. महौजसञ्ज्वलनसमानवर्चसम्. महौजसञ्ज्वलनसमानवर्चसम्. भयङ्करः प्रलय इवाग्निरुत्थितः. विनाशयन् युगपरिवर्तनान्तकृत्. खगेश्वरं शरणमुपागता वयम्. महौजसञ्ज्वलनसमानवर्चसम्. You rise like the fire, which at the changes of the yuga
and at the dissolution of the creation destroys everything. O King of birds, having come to you, we seek your protection. You move in the sky, your energy is great, you are as mighty as the fire. Bhayankara pralaya ivagniruddhitaha vinashayan yuga parivartanantakrit खगेश्वरं शरणमुपागता वयं महौजसं ज्वलनसमानवर्चसम् तडित्प्रभं वितिमिरमभ्रगोचरम् तडित्प्रभं वितिरिममभ्रगोचरम् वितिमिरम् तडित्प्रभं वितिमिमरं भ्रगोचरम् Why maram? Vitimiram abhra. तडित्प्रभं वितिमिरं भ्रगोचरम्. No, vitimiram, then abhra is there, na? Vitimiramabhra. Vitimiram abhra. तडित्प्रभं वितिमिरमभ्रगोचरम्. Go, not bro. गोचरम्. महाबलं गरुडमुपेत्य खेचरम् महाबलं गरुडमुपेत्य खेचरम्. परावरं वरदमजय्य विक्रमम् परावरं वरदमजय्य विक्रमम्. तवौजसा सर्वमिदं प्रतापितम् तवौजसा सर्वमिदं प्रतापितम्. तडित्प्रभं वितिमिरं भ्रगोचरम्. वितिमिरमभ्रगोचरम्. Is it correct? Yeah. महाबलं गरुडमुपेत्य खेचरम् परावरं वरदमजय्य विक्रमम् तवौजसा सर्वमिदं प्रतापितम्. Your brightness is like the lightning. You are the dispeller of darkness. You reach the very clouds. You are mighty bird Garuda. You are both the cause and the effect. You are the dispenser of boons and invincible in prowess. Tadiprabham vitimiram abhragocharam mahabalam garudamupetya khecharam परावरं वरदमजय्य विक्रमं तवौजसा सर्वमिदं प्रतापितं जगत्प्रभो तप्तसुवर्णवर्चसा जगत्प्रभो तप्तसुवर्णवर्चसा त्वं पाहि सर्वांश सुरान् महात्मनः त्वं पाहि सर्वांश्च सुरान् महात्मनः भयान्विता नभसि विमानगामिनः भयान्विता नभसि विमानगामिनः विमानिता विपथगतिं प्रयान्ति ते विमानिता विपथगतिं प्रयान्ति ते जगत्प्रभो तप्तसुवर्णवर्चसा त्वं पाहि सर्वांश्च सुरान् महात्मनः भयान्विता नभसि विमानगामिनः विमानिता विपथगतिं प्रयान्ति ते. O Lord of the universe, by your brilliance, like the heated gold, protect the noble celestials who have been frightened, are flying along the heaven in all directions. Jagat Prabho Tapta Suvarna Varchasa Tvam Pahi Sarvamsha Suran Mahatmanaha Bhayanvita Nabhasi Vimana Gaminaha Vimanita Vipathagatim Prayanti Te ऋषे सुतस्त्वमसि दयावतः प्रभो ऋषे सुतस्तममसि दयावतः प्रभो ऋषे सुतस्त्वमसि दयावतः प्रभो महात्मनः खगवरकश्यपस्यः समाकृधः कुरु जगतोदयां पराम् समाकृधः कुरु जगतोदयां पराम् त्वमीश्वरः प्रशममुपैहि पाहि नः
त्वमीश्वरः प्रशममुपैः पाहि नः ऋषेः सुतस्त्वमसि दयावतः प्रभो महात्मनः खगवरकश्यपस्यः समाकृधः कुरु जगतोदयां परां त्वमीश्वरः प्रशममुपैः पाहि नः Shamam Opaihi. O best of birds, you are the son of the merciful and high-souled Rishi Kashyapa. You are the Lord of all. Therefore, do not be angry with the universe. Have mercy for it. You are the Supreme Lord. Assuage your anger and save us. Rishe sutastvamasi dayavatah prabho mahatmanah khagavara kashyapasyaha समाकृतः कुरु जगतोदयां परां त्वमीश्वरः प्रशममुपैः पाहि नः महाशनिस्फुरितसमस्वनेन ते महाशनिस्फुरितसमस्वनेन ते दिशोऽम्बरं त्रिदिवमियं च मेदिनी दिशोऽम्बरं त्रिदिवमयं च मेदिनी चलन्ति नः खगहृद्यानि चानिशम् चलन्ति नः खगः हृदयानि च चानिशम् हृदयानि हृद्यानि चलन्ति नः खगहृद्यानि चानिशम् निगृह्यतां वपुरिदमग्निसन्निभम् निगृहीत्यां वपुरिदमग्निसन्निधम् निगृह्यतां गृह्य ओके निगृह्यतां वपुरिदमग्निसन्निभम् महाशनिस्फुरितसमस्वनेन ते दिशोऽम्बरं त्रिदिवमियं च मेदिनी चलन्ति नः खगहृद्यानि चानिशम् निगृह्यतां वपुरिदमग्निसन्निभम् निगृह्य हन्य निगृह्य निगृह्यतां वपुरिदमग्निसन्निभम् The 10 points, the skies, the heavens, the earth and our hearts, O bird, are continuously trembling at your voice, loud as the roar of thunder. Diminish your body, which is like the fire. Mahashani spurita samasvanena te dishombaran tridivamiyam cha medini chalanti nah khagaradhyani chanisham nigrihyatam vapuridam agni sannibham तव द्युतिं कुपितकृतान्तसन्निभाम् तव द्रुतिं कुपितकृतान्तसन्निभाम् निशम्य नश्चलति मनोव्यवस्थितम् निशम्य नश्चलति मनोव्यवस्थितम् प्रसीद नः पतगपते प्रयाचताम् प्रसीद नः पतगपते प्रयाचताम् शिवश्च नो भव भगवन् सुखावहः शिवश्च नो भव भगवन् सुखावहः एवं स्तुतः सुपर्णस्तु एवं स्तुतः no, that is a different. एवं स्तुतः सुपर्णस्तु एवं स्तुतः सुपर्णस्तु एवं स्तुतः सुपर्णस्तु एवं स्तुतः सुपर्णस्तु देवैः सर्षिगणैस्तदा देवैः सर्षिगणैस्तदा तेजसः प्रतिसंहारम् तेजसः प्रतिसंहारम् आत्मनः सचकारः आत्मनः सचकारः प्रसीद नः पतगपते प्रयाचतां शिवश्च नो तव द्युतिं कुपितकृतान्तसन्निभां निशम्य नश्चलति मनोव्यवस्थितम् प्रसीद नः पतगपते प्रयाचतां शिवश्च नो भव भगवन् सुखावहः एवं स्तुतः सुपर्णस्तु देवैः सर्षिगणैस्तदा तेजसः प्रतिसंहारम्
आत्मानः सचकारः आत्मानो आत्मनः सचकार. आत्मनः सचकारः Thank you, Sachin. Our hearts, losing all equanimity, are trembling at your splendor, resembling that of the angry Yama. O King of birds, we pray to you, be kind towards us, bestow on us, O Bhagavan, benefit, fortune, and happiness. Having been thus adored by all the celestials and rishis, the bird of beautiful feathers diminished his own energy and splendor. तवद्युतिं कुपितकृतान्तसन्निभां निशम्य नश्चलति मनो व्यवस्थितम् प्रसीद नः पतगपते प्रयाचताम् शिवश्च नो भव भगवन् सुखावहः एवं स्तुतः सुपर्णस्तु देवैः सर्षिगणैस्तदा तेजसः प्रतिसंहारम् आत्मनः सचकारः. We enter 24th chapter now, same Astika Parva continuing. And same story of Garuda is continued. Lakshmi ji. Just give me a few minutes. I'll be back in. Let's start. Sautiruvacha तौतिरुवाच सश्रुत्वाथात्मनो देहम् सश्रुत्वाथात्मनो देहम् सुपर्णः प्रेक्ष्य च स्वयम् सुपर्णः प्रेक्ष्य च स्वयम् शरीरप्रतिसंहारम् शरीरप्रतिसंहारम् आत्मनः सम्प्रचक्रमे आत्मनः सम्प्रचक्रमे सौतिरुवाच सश्रुत्वाथात्मनो देहम् सुपर्णः प्रेक्ष्य च स्वयम्
शरीरप्रतिसंहारम् आत्मनः सम्प्रचक्रमे. Sauti said, having heard of the hugeness of his body and seeing it himself, he began to diminish his body. सौतिरुवाच सश्रुत्वाथात्मनो देहं सुपर्णः प्रेक्ष्य च स्वयं शरीरप्रतिसंहारम् आत्मनः सम्प्रचक्रमे. सुपर्ण उवाच सुपर्ण उवाच न मे सर्वाणि भूतानि न मे सर्वाणि भूतानि बिभिर्युर्देहदर्शनात्. बिभिर्युर्देहदर्शनात्. बिभिर्युः, ओके. भीमरूपात् समुद्विग्नाः भीमरूपात् समुद्विग्नाः तस्मात् तेजस्तु संहरे. तस्मात् तेजस्तु संहरे. सुपर्ण उवाच न मे सर्वाणि भूतानि बिभिर्युर्देहदर्शनात्. भिर्नो बिभिर्युर्. बिभिर्युर्देहदर्शनात् भीमरूपात् समुद्विग्नाः तस्मात् तेजस्तु संहरे. No one need be afraid of seeing my body. As you are also very much frightened at its sight, I shall diminish it. Suparna uvacha न मे सर्वाणि भूतानि बिभिर्देहदर्शनात् भीमरूपात् समुद्विग्नाः तस्मात् तेजस्तु संहरे. सौतिरुवाच सौतिरुवाच ततः कामगमः पक्षी ततः कामगमः पक्षी कामवीर्यो विहङ्गमः कामवीर्यो विहङ्गमः अरुणं चात्मनः पृष्ठम् अरुणं चात्मनः पृष्ठम् आरोप्य स पितुर्गृहात् आरोप्य स पितृगृहात् मातुरन्तिकमागच्छत् मातुरन्तिकमागच्छत् परन्तीरं महोदधेः. परन्तीरं महोदधेः तत्रारुणश्च निक्षिप्तः तत्रारुणश्च निक्षिप्तः दिशं पूर्वां महाद्युतिः. दिशं पूर्वां महाद्युतिः सूर्यस्तेजोभिरत्युग्रैः सूर्यस्तेजोभिरत्युग्रैः लोकान् दध्मुमना यदा. लोकान् दग्धुमना यदा. सौतिरुवाच ततः कामगमः पक्षी कामवीर्यो विहङ्गमः अरुणं चात्मनः पृष्ठम् आरोप्य स पितुर्गृहात् मातुरन्तिकमागच्छत् परन्तीरं महोदधेः तत्रारुणश्च निक्षिप्तः दिशं पूर्वां महाद्युतिः सूर्यस्तेजोभिरत्युग्रैः लोकान् दग्धुमना यदा. Sauti said, then the bird, capable of going everywhere at will and of calling all energy at will, placing his brother Aruna on his back, went from his father's house to that of his mother, which was situated on the other side of the ocean. He placed in the east Aruna of great splendor when the sun determined to burn the world with its fearful rays. Sautiruvacha ततः कामगमः पक्षी कामवीर्यो विहङ्गमः अरुणं चात्मनः पृष्ठम् आरोप्य स पितुर्गृहात् मातुरन्तिकमागच्छत् परन्तीरं महोदधेः तत्रारुणश्च निक्षिप्तः दिशं पूर्वां महाद्युतिः सूर्यस्तेजोभिरत्युग्रैः लोकान् दग्धुमना यदा. रुरुरुवाच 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 किमर्थं भगवान् सूर्यः किमर्थं भगवान् सूर्यः लोकान् दग्धुमनास्तदा. लोकान् दग्धुमनास्तदा
किमस्यापहृतं देवैः किमस्यापहृतं देवैः येने येनेमं मन्युराविशत् येनेमं मन्युराविशत् जुरुर्वाच किमर्थं भगवान् सूर्यः लोकान् दग्धुमनास्तदा किमस्यापहृतं देवैः येनेमं मन्युराविशत् Ruru said, What for did the highly noble sun resolve to burn the world? What wrongs were done to him by the celestials that he grew angry? Ruruvacha kimartham bhagavan suryaha lokan dagdhumanastada kimasyapahritan devaihi yene manyuravishat pramatiruvacha प्रमतिरुवाच चन्द्रादित्यैर्यदा राहुः चन्द्रादित्यैर्यदा राहुः आख्यातो ह्यमृतं पिबन् आख्यातो ह्यमृतं पिबन् वैरानुबन्धं कृतवान् न एण्डिङ्ग् वैरानुबन्धं कृतवान् चन्द्रादित्ये तदा नघ चन्द्रादित्येतदा नघ प्रमतिरुवाच चन्द्रादित्यैर्यदा राहुः आख्यातो ह्यमृतं पिबन् वैरानुबन्धं कृतवान् चन्द्रादित्येतदा तदा नघ In the translation, it is saying Sauti said, but in that it is Pramati Uvacha. O sinless one, from the day on which Rahu was discovered by Surya and Chandra in the act of drinking the ambrosia, he bore a deadly enmity towards them. Pramatiruvacha Chandradityairyada Rahuhu Akhyato Hyamritam Piban Vairanubandham Kritavan Chandradityetadanatha Vadhyamane Grahenatha वध्यमाने ग्रहेणाथ आदित्ये मन्युराविशत् आदित्ये मन्युराविशत् सुरार्थाय समुत्पन्नः सुरार्थाय समुत्पन्नः रोषो राहोस्तु मां प्रति रोषो राहोस्तु मां प्रति बध्यमाने ग्रहेणाथ आदित्ये मन्युराविशत् सुरार्थाय समुत्पन्नः रोषो राहोस्तु मां प्रति When Rahu began to devour Surya, he became angry and thought, this enmity of Rahu has risen from my benefiting the celestials. Vadhyamane grahenatha aditye manyuravishat surarthaya samutpannaha rosho rahostu mam prati bahvanarthakaram papam बह्वन्नर्थकरं पापम् एकोऽहं समवाप्नुयाम् एकोऽहं समवाप्नुयाम् सहाय एव कार्येषु सहाय एव कार्येषु 1 2 3 4 5 6 7 8 च is coming next. So कार्येषु च actually should have च कृच्छ्रेषु दृश्यते चकृच्छ्रेषु दृश्यते something wrong. बह्वनर्थकर 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 there is some chandas problem over there. Okay. बह्वनर्थकरं पापम् एकोऽहं समवाप्नुयाम् सहाय एव कार्येषु चकृच्छ्रेषु दृश्यते And I am alone to suffer from this great evil. I do not get any help at this difficulty. Sahayaiva karyeshu kruchrushu. What word would have been missed over there? No, is it?
No has to come. No. Two words have to Sahaya come. eva karye. Two words have to come. Bahu anarthakaram papam. Okay. Ekah aham samapnuyat. Okay. I am alone to suffer from this great evil. Okay. Sahaya eva karyeshu. Shri. I do not get any. Aham some. So saha 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7. Sahaya eva. If we bring the cha before and then give na and join eva into sahayaiva, sahayaiva would happen. Sahayeva, sahayeva. Sahayeva cha karyeshu na kruchreshu. No. Sahayeva karyeshu na kruchreshu cha drishyate. So na we should add and cha we should keep after kruchreshu. Then it will fit. Let's see like this. Sahaya eva karyeshu na cha kruchreshu drishyate or na kruchreshu cha drishyate. Nacha kuchre. Right? Nacha. Na cha kruchreshu drishyate. Or So can it we'll be put Chakreshu na drishyate? It's not possible, is it? that's what. Na drishyate or na kruchreshu cha drishyate. Na kruchreshu cha drishyate. Na. Yeah. So if we will make it na in the first, na kruchreshu cha drishyate. That way we can make. Okay. Sahaya eva karyeshu na kruchreshu cha drishyate. It will fit like this. Bahvanarthakaram papam ekohau samavapnuyam sahaya eva karyeshu na kritsreshu cha drishyate. Okay. And I am alone to suffer from this great evil. I do not get any help at this difficulty. This difficulty. Okay. Bhavanarthakaram papam ekoham samavapnuyam sahaya eva karyeshu na kruchreshu cha drishyate pashyanti grasyamanam mam Pashyanti grasyamanam mam sahante vaidivaukasah sahante vaiti vaukasaha maloka vinashartham tasmalloka vinashartham yavatisthena संशयः ह्यवतिष्ठेन संशयः पश्यन्ति ग्रस्यमानं मां सहन्ते वैदिवौकसः तस्माल्लोकविनाशार्थं ह्यवतिष्ठेन संशयः. The inhabitants of the celestial regions unconcernedly see me devout, and they quietly brook it. Therefore, I must make an attempt to destroy the worlds. There is no doubt about it. Pashyamti grasyamanam mam sahante vaidivaukasah tasmaloka vinashartham yavatisthena संशयः evam kritamati suryaha. एवं कृतमते सूर्यः ह्यस्तमभ्यगमद्गिरिम् ह्यस्तमभ्यगमद्गिरिम् तस्माल्लोकविनाशाय तस्माल्लोकविनाशाय सन्तापयत भास्करः
सन्तापयत भास्करः एवं कृतमतिः सूर्यः ह्यस्तमभ्यगमद्गिरिं तस्माल्लोकविनाशाय सन्तापयत भास्करः. With his resolution, Surya went to the western mountains and from that place began to scatter his scorching rays to destroy the worlds. Evam kritamati Suryaha ह्यस्तमभ्यगमद्गिरिं तस्माल्लोक vinashaya santapayata bhaskaraha ततो देवानुपागम्य ततो देवानुपागम्य प्रोचुरेवं महर्षयः प्रोचुरेवं महर्षयः अद्यार्धरात्रसमये अद्यार्धरात्रसमये सर्वलोकभयावहः सर्वलोकभयावहः उत्पत्स्यते महानन्दाः उत्पत्स्यते महान् दाहः उत्पत्स्यते महान् दाहः त्रैलोक्यस्य विनाशनः त्रैलोक्यस्य विनाशनः. ततो देवानुपागम्य क्रोचुरेवं महर्षयः अद्यार्धरात्रसमये सर्वलोकभयावहः उत्पत्स्यते महान् दाहः त्रैलोक्यस्य विनाशनः. Thereupon the great rishis came to the celestials and said, "Today in the middle of the night, a fire fearful to all creatures will rise to destroy the universe. Tato devanupagamya prochurevam maharshayah adyardharatra samaye sarvaloka bhayavaha utpatsyate mahandaha त्रैलोक्यस्य विनाशनः ततो देवाः सर्षिगणाः ये विसर्ग ततो देवासर्षिगणाः उपगम्य पितामहम् उपगम्य पितामहम् अब्रुवन् किमिवेहाद्य ब्रुवन् किमिवेहाद्य महद्दाह कृतं भयम् महद्दाह कृतं भयम्. ततो देवासर्षिगणाः उपगम्य पितामहम् अब्रुवन् किमिवेहाद्य महद्दाह कृतं भयम्. Then the celestials with the rishis went to the grand Sire Brahma and said, "What is this great and fearful heat today?" Tato deva sarshiganaha upagamya pitamaham abruvan kimive hadya mahaddaha kritam bhayam natavadrishyate suryaha न तावदृश्यते सूर्यः kshayoyam pratibhati cha त्रयोऽयं प्रतिभाति च उदिते भगवद्भानौ उदिते भगवद्भानौ कथमेतद्भविष्यति कथमेतद्भविष्यति न तावदृश्यते सूर्यः क्षयोऽयं प्रतिभाति च उदिते भगवद्भानौ कथमेतद्भविष्यति. The sun has not as yet risen. Still, destruction of the world is obvious. What will happen when he rises? न तावदृश्यते सूर्यः क्षयोऽयं प्रतिभाति च उदिते भगवद्भानौ कथमेतद्भविष्यति. You continue with the second round and complete the chapter. Then we will start second round. From you we'll start the second round now. So we'll go on the opposite. Pitamaha uvacha पितामह उवाच एष लोक विनाशाय एष लोकविनाशाय प्रविरुद्यन्तु मुद्यतः प्रविरुद्यन्तुमुद्यतः पश्यन्नेव हि लोकान् सः दृश्यन्नेव हि लोकान् सः भस्मराशीकरिष्यति भस्मराशीकरिष्यति.
पितामह उवाच एष लोकविनाशाय रविरुद्यन्तुमुद्यतः दृश्यन्नेव हि लोकान् सः भस्मराशीकरिष्यति. Brahma said, see, like Pitamaha Uvacha, translation is like Brahma said. So I don't know whether Pramati Uvacha and Sauti Pramati and Sauti are used as synonym. That could also be a possibility. So we need to figure out whether Pramati and Sauti are same. It could be just a thought came now. So Brahma said, the sun is ready to rise in order to destroy the world. As soon as he will rise, he will burn everything into ashes. Pitamaha uvacha, esha loka vinashaya, ravirudyantumudyataha, drishyanneva hi lokan saha, bhasmarashi karishyati, tasya pratividhanancha. तस्य प्रतिविधानं च विहितं पूर्वमेव हि विहितं पूर्वमेव हि कश्यपस्य सुतो धीमान् कश्यपस्य सुतो धीमान् अरुणेत्यभिविश्रुतः अरुणेत्यभिविश्रुतः महाकायो महातेजाः महाकायो महातेजाः स स्थास्यति पुरोरवेः सस्थास्यति पुरोरवेः करिष्यति च सारथ्यम् करिष्यति च सारथ्यम् तेजश्चास्य हरिष्यति तेजश्चास्य हरिष्यति लोकानां स्वस्ति चैवं स्यात् the ending लोकानां स्वस्ति चैवं स्यात् ऋषीणां च दिवौकसाम् ऋषीणां च दिवौकसाम् तस्य प्रतिविधानं च विहितं पूर्वमेव हि कश्यपस्य सुतो धीमान् अरुणोत्यभिविश्रुतः महाकाय sorry कश्यपस्य सुतो धीमान् अरुणेत्यभिविश्रुतः महाकायो महातेजाः सस्थास्यति पुरोरवेः करिष्यति च सारथ्यम् तेजश्चास्य हरिष्यति लोकानां स्वस्ति चैवं स्यात् ऋषीणां च दिवौकसाम्. I have, however, provided the remedy beforehand. The wise son of Kashyapa, known by the name of Aruna, has a huge body. He will sit before the sun as his charioteer and will take away all his energy. This will secure the good of the world, of the rishis and of the celestials. Tasya pratividhanancha vihitam purvamev hi kashyapasya suto dhiman karunetyabhivishrutaha महाकायो महातेजाः सस्थास्यति पुरोरवेः करिष्यति च सारथ्यम् तेजश्चास्य हरिष्यति लोकानां स्वस्ति चैवं स्यात् ऋषीणां च दिवौकसाम्. प्रमतिरुवाच ततः पितामहाज्ञातः सर्वं चक्रे तदारुणः उदितश्चैव सविता करुणेन समावृतः. प्रमतिरुवाच ततः पितामहाज्ञातः सर्वं चक्रे तदारुणः उदितश्चैव सविता ह्यरुणेन समावृतः. Again in the translation it is Sauti said. So Sauti and Pramati should be same. Sauti said, thereupon Aruna, ordered by the grandsire, did all that he was commanded to do. The sun rose covered by Aruna. So now we know from Mahabharata reference who carried Aruna where, how Garuda was born, how Garuda carried him by his father Kashyapa's words, and he carried to the other side of the ocean, that means to the sea, east side,
where the sun was supposed to rise, because sun was supposed to burn. And why? Because Aruna is absorbing all sun's heat. So all this is revealed over here now. प्रमतिरुवाच ततः पितामहाज्ञातः सर्वं चक्रे तदारुणः उदितश्चैव सविता ह्यरुणेन समावृतः एतत्ते सर्वमाख्यातम् एतत्ते सर्वमाख्यातम् यत् सूर्यं मन्युराविशत् यत् सूर्यं मन्युराविशत् अरुणश्च यथैवास्य अरुणश्च यथैवास्य सारथ्यमकरोत् प्रभुः सारथ्यमकरोत् प्रभुः भूय एवापरं प्रश्नम् भूय एवापरं प्रश्नम् शृणु पूर्वमुदाहृतम् शृणु पूर्वमुदाहृतम् एतत्ते सर्वमाख्यातम् यत् सूर्यं मन्युराविशत् अरुणश्च यथैवास्य सारथ्यम् अकरोत् प्रभुः भूय एवापरं प्रश्नम् शृणु पूर्वमुदाहृतम् Thank you, Lakshmi. I have told you why Surya was in anger and how Aruna was appointed his charioteer. Here next, the reply to the other question asked by you a little while ago. Etatte sarvamakhyatam yat suryam manyuravishat arunascha yathaivasya sarathyamakarot prabhuः भूय एवापरं प्रश्नं शृणु पूर्वमुदाहृतम्. Lalita. So we get into the next chapter. Same Astika Parva is continuing. Story of Garuda is still continuing. Sautiruvacha. सौतिरुवाच Yatah Kamagamah Pakshi. ततः कामगमः पक्षी Mahaviryo Mahabalaha. महावीर्यो महाबलः Maturantikamagachat. मातुरन्तिकमागच्छत् Paramparam Mahodadhehe. परम्पारं महोदधेः सौतिरुवाच ततः कामगमः पक्षी महावीर्यो महाबलः मातुरन्तिकमागच्छत् परम्पारं महोदधेः Maturantikamagachat Paramparam Tiram Mahodadehe. In the fourth verse of last chapter, we saw this phrase. Now again it has come. Then the bird of great, Sauti said, then the bird of great strength and energy, capable of going everywhere at will, went to his mother on the other side of the great ocean. Sautiruvacha tatah kamagamav pakshi mahaviryo mahabalaha maturantikamagachat paramparam mahodadhehe yatra savinata tasmin यत्र सा विनता तस्मिन् पणितेन पराजिता पणितेन पराजिता अतीव दुःखसन्तप्ता अतीव दुःखसन्तप्ताः दासीभावमुपागता सासी भावमुपागता यत्र सा विनता तस्मिन् पणितेन पराजिता अतीव दुःखसन्तप्ताः दासी सन्तप्ताः no. There is no visarga. Okay. अतीव दुःखसन्तप्ता दासी भावमुपागता. There lived Vinata in great affliction after losing the wager and becoming a slave. Yatra sa vinata tasmin panitena parajita ativa dukkha santapta dasi bhavamupagata tatah kadachid vinatam ततः कदाचिद् विनताम् pranatam putra sannidhau काले चाहूय वचनम् कद्रूरिदमभाषत वैदम
काले चाहूय वचनं कद्रूरिदमभाषत कद्रूरिदमा कद्रूरिदमभाषत नागानामालयं भद्रे नागानामालयं भद्रे सुरम्यं चारुदर्शनम् सुरम्यं चारुदर्शनम् समुद्रकुक्षावेकान्ते समुद्रकुक्षावेकान्ते समुद्रकुक्षौ एकान्ते यान्तवन्तः सन्ति तत्र मां विनतेन तत्र मां विनतेन ततः कदाचिद्विनतां प्रणतां पुत्रसन्निधौ काले चाहूय वचनं कद्रुरितमभाषत नागानामालयं भद्रे सुरम्यं चारुदर्शनं समुद्रकुक्षौ वेकान्ते तत्र मां विनतेन Kadruridama, that is the pronunciation. Sometime after, on a certain day, Kadru called Vinata, who prostrated herself before her and said before her son Garuda, O gentle Vinata, take me to the beautiful and delightful abode of the Nagas, which is situated in the deep recess of the sea. ततः कदाचित् विनतां प्रणतां पुत्रसन्निधौ काले चाहूय वचनं कद्रुरिदमभाषत नागानामालयं भद्रे सुरम्यं चारुदर्शनं समुद्रकुक्षावेकान्ते तत्र मां विनतेन ततः सुपर्णमाता ताम् अवहत् सर्पमातरम् पन्नगान् गरुडश्चापि मातुर्वचनचोदितः ततः सुपर्णमाता ताम् अवहत् सर्पमातरम् पन्नगान् गरुडश्चापि मातुर्वचनचोदितः. Thereupon the mother of the bird took upon her shoulder the mother of the snakes. Garuda, also requested by his mother, took the snakes on his back. Tata suparnamata tam avahat sarpamataram vannagan garudaschapi matur vachana choditaha sasuryamabhito yati vainateyo vihangamaha सूर्यरश्मिप्रतप्ताश्च मूर्छिताः पन्नगा भवन् स सूर्यमभितो याति वैनतेयो विहङ्गमः सूर्यरश्मिप्रतप्ताश्च मूर्छिताः पन्नगा भवन्. Suryarashmik The son of Vinata, the bird, began to ascend towards the sun, and the snakes, scorched by the rays of the sun, all fainted away. Sasuryamabhito yati vainateyo vihangamaha suryarashmiprataptascha मूर्छिताः पन्नगा भवन् तदवस्थान् सुतान् दृष्ट्वा कद्रुः शक्रमथास्तुवत् नमस्ते सर्वदेवेश नमस्ते बलसूदन तदवस्थान् सुतान् दृष्ट्वा कद्रुशक्रमथास्तुवत् नमस्ते सर्वदेवेश नमस्ते बलसूदन. Seeing her sons in this plight, Kadru began to praise Indra thus. I bow to you, O Lord of Celestials. I bow to you, O Slayer of Bala. Tadavasthan sutan drishtva kadru shakramatastuvat
नमस्ते सर्वदेवेश नमस्ते बलसूदन नमुचिघ्न नमस्तेस्तु नमुचिघ्न नमस्तेस्तु सहस्राक्ष शचीपते सहस्राक्षशचीपते सर्पाणां सूर्यतप्तानां सर्पाणां सूर्यतत्तानां वारिणा त्वं प्लवो भव वारिणा त्वं प्लवो भव नमुचिघ्न नमस्तेस्तु सहस्राक्षशचीपते सपर्णां सूर्यतप्तानां वारिणा त्वं प्लवो भव O slayer of Namuchi, I bow to thee. O God of thousand eyes, O Lord of Shachi, save my sons, oppressed by the rays of the sun by your showers. Namuchighna namastestu sahasraksha Shachipate sarpanam suryataptanam varina tvam plavo bhava tvameva paramantranam त्वमेव परमन्त्राणम् अस्माकमरोत्तम अस्माकमरोत्तम ईशो ह्यसि पयस्रष्टुम् ईशो ह्यसि पयस्रष्टुम् त्वमनल्पं पुरन्दर त्वमनल्पं पुरन्दर त्वमेव परमन्त्राणम् अस्माकमरोत्तम ईशो ह्यसि पयस्रष्टुम् त्वमनल sorry त्वमनल्पं पुरन्दर sorry अनल्पं त्वमनल्पम् त्वमनल्पं पुरन्दर. Thank you, Lalita Ma. You are a great protector, O best of gods, O Purandara. You can grant rains in torrents. Tvameva paramam tranam asmakamamarottama Isho hyasi payasrashtum Tvamanalpam Purandara. Radha Krishnan ji. Tvameva meghastvam vayuhu त्वमेव मेघस्त्वं वायुः त्वमग्निर्विद्युतोऽम्बरे त्वमग्निर्विद्युदोऽम्बरे त्वमभ्रगणविक्षेप्ता त्वमभ्रगणविक्षेप्ता विक्षेप्ताः will give visarga. Visarga is that vikshepta. God. No, we'll not give visarga. We'll keep it like that. त्वामेवाहुर्महाधनम् त्वामेवाहुर्महाधनम् त्वमेव मेघस्त्वं वायुः त्वमग्निर्विद्युदोऽम्बरे त्वमभ्रगणविक्षेप्ता त्वामेवाहुर्महाधनम्. You are Vayu. You are the clouds. You are Agni. You are the lightning in the sky. You are the propellers of the clouds. Vikshiptaha only. And therefore you are called the great clouds. Tvameva meghastvam vayuhu tvamagnirvidyutombare tvamabhragana viksheptaha tvamaevahurmahadhanam tvam vajramatulang ghoram त्वं वज्रमधुलं घोरम् घोषवांस्त्वं बलाहकः कोशवांस्त्वं बलाहकः द्रष्टा त्वमेव लोकानाम् स्रष्टा त्वमेव लोकानां संहर्ता चापराजितः संहर्ता चापराजितः त्वं वज्रमधुलं घोरं घोषवांस्त्वं बलाहकः स्रष्टा त्वमेव लोकानां संहर्ता चापराजितः. You are the incomparable thunder. You are the roaring clouds. You are the creator and the destroyer of the worlds. You are unconquerable. Tvam vajramatulang ghoram
घोषवांस्त्वं बलाहकः स्रष्टा त्वमेव लोकानां संहर्ता चापराजितः त्वं ज्योतिः सर्वभूतानां त्वं ज्योतिः सर्वभूतानां त्वमादित्यो विभावसुः त्वमादित्यो विभावसुः त्वं त्वं महद्भूतमाश्चर्यम् त्वं महद्भूतमाश्चर्यम् त्वं राजा त्वं सुरोत्तमः त्वं राजा त्वं सुरोत्तमः त्वं ज्योतिः सर्वभूतानां त्वमादित्यो विभावसुः त्वं महद्भूतमाश्चर्यम् त्वं राजा त्वं सुरोत्तमः You are the light of all creatures. You are Aditya and Vibhavasu. You are the highest knowledge. You are wonderful. You are king. You are the best of celestials. Tvam Jyoti Sarva Bhutanam Tvam Adityo Vibhavasuhu Tvam Mahadbhutamascharya Tvam Raja Tvam Surottamaha Tvam Vishnustvam Sahasrakshaha त्वं विष्णुस्त्वं सहस्राक्षः त्वं देवस्त्वं परायणम् त्वं देवस्त्वं परायणम् त्वं सर्वमनृतं देवः त्वं सर्वमनृतं देवः त्वं सोमः परमार्चितः त्वं सोमः परमार्चितः त्वं विष्णुस्त्वं सहस्राक्षः त्वं देवस्त्वं परायणम् त्वं सर्वमनृतं देवः त्वं सोमः परमार्चितः You are Vishnu. You have 1,000 eyes. You are a deity. You are the final refuge. You are all ambrosia. You are much adored Soma. Tvam Vishnustvam Sahasrakshaha Tvam Devastvam Parayanam Tvam Sarvamanrutam Devaha Tvam Somah Paramarchitaha Tvam Muhurtastithistvancha त्वं मुहूर्तस्थितिस्त्वं च त्वं लवस्त्वं पुनः क्षणः त्वं लवस्त्वं पुनः क्षणः पुनः फुल् त्वं लवस्त्वं पुनः क्षणः शुक्लस्त्वं बहुलस्त्वं च शुक्लस्त्वं बहुलस्त्वं च कलाकाष्ठा त्रुटिस्तथा कलाकाष्ठा त्रुटिस्तथा संवत्सरर्तवो मासा संवत्सरर्तवो मासा मासाः संवत्सरर्तवो मासाः रजन्यश्च दिनानि च रजन्यश्च दिनानि च त्वं मुहूर्तस्थितिस्त्वं च त्वं लवस्त्वं पुनः क्षणः शुक्लस्त्वं बहुलस्त्वं च कलाकाष्ठा त्रुटिस्तथा संवत्सरर्तवो मासाः रजन्यश्च दिनानि च You are moments, you are the tithis, you are the lava, you are the kshana, you are the white fortnight, you are the kala, kashtha, truti, you are the year, seasons, months, the nights and the days. Tvam muhurtastithistvancha, tvam lavastvam punaha kshanaha, shuklasvam bahulastvancha, kala kashtha tritistatha, samvatsarartavo masaha, रजम्यश्च दिनानि च त्वमुत्तमास गिरिवनावसुन्धरा त्वमुत्तमा स गिरिवना वसुन्धरा सभास्करं वितिमिरमम्बरं तथा सभास्करं विरिमभम्बरं तथा वितिमिरम् अम्बरम् विधिमिरमम्बरं तथा
महोदधिः सतिमितिमिङ्गिलस्तथा महोदधिः सदिमितिमिङ्गिल तिमितिमिङ्गिल महोदधिः सदिमितिमिङ्गलंस्तथा गिल महोदधिस्तिमितिमिङ्गिलस्तथा तीनो महोदधिः तिमिङ्गिल महोदधिः सतिमितिमिङ्गिलस्तथा करेक्ट महोर्मिमान् बहुमकरो झषाकुलः महोर्मिमान् बहुमकरो कुलः त्वमुत्तमा सगिरिवा वसुन्धरा गिरिवना त्वमुत्तमा सगिरिवना वसुन्धरा सभास्करं वितिमिरमम्बरं तथा महोदधिः सदिमितिमिङ्गिलास्तथा Yes. महोर्मिमान् मकरो चषाकुलः You are the beautiful earth with its mountains and forests. You are the clear sky with the sun that drives away all darkness. You are the great ocean with heaving billows and abounding in timingilas, timis, makaras, and various other fishes. त्वमुत्तमा सगिरिवना वसुन्धरा सभास्करं वितिमिरमम्बरं तथा महोदधिः सतिमितिमिङ्गिलस्तथा महोर्मिमान् बहुमकरो झषाकुलः महायशास्त्वमिति सदाभिपूज्यसे महायशास्त्वमिति पूज्यसे मनीषिभिर्मुदितमना महर्षिभिः मनीषिभिर्मुदितमना महर्षिभिः अभिष्टुतः पिबसि च सोममध्वरे अभिष्टुतः पिबसि च सोममध्वरे वषट्कृतान्यपि हवींषि भूतये वषट्कृतान्यपि च हवींषि भूतये महायशास्त्वमिति सदा विपूज्यते महायशास्त्वमिति सदा विपूज्यसे मनीषिभिर्मुदितमना महर्षिभिः अभिष्टुतः पिबसि च सोममध्वरे वषट्कृतान्यपि च हवींषि श्रूयत्रूतये भूतये You are of renown. You are always adored by the wise and great contemplative rishis. You drink the soma juice and the clarified butter offered with sacred invocation in the sacrifices. Mahayashastvamiti sadabhipujyase manishibhirmuditamana maharshibhihi abhishtutah pibasi cha soma madhvare vashatkrutanyapi cha havimshi bhutaye. How much ever time we increase, again that extra time, our time is over and still we have one more verse to come. God live us. Vam viprai satatamihe phalartham. Tam viprai satatamihe phalartham. Vedangeshvatulabalaugagiyase cha. वेदाङ्गेष्वतुलबलैकगीयसे च वेदाङ्गेष्वतुलबलौकगीयसे च त्वद्धेतोर्यजनपरायणा द्विजेन्द्रा वेदाङ्गान्यभिगमयन्ति सर्वयत्नैः वेदाङ्गान्यपि
गमयन्ति सर्वयत्नैः त्वं विप्रैः सददमिहेज्यसे फलार्थं वेदाङ्गेष्वदुलबलौकगीयसे च त्वद्वेदोर्यजनपरायणद्विजेन्द्र वेदाङ्गान्यभिगमं गमयन्ति सर्वयत्नैः. Thank you, Radha Krishnanji. You are always worshipped in the sacrifices by the Brahmanas, desirous of receiving fruits. O God of incomparable strength, you are sung in the Vedas. It is for this reason that the learned Brahmanas engaged in sacrifices study the Vedangas with all care. Tam viprai satatamihedyase phalartham vedangeshvatulabalaugagiyase cha tvadhetoriyajana parayana dvijendraha. We have to give visarga over there. Vedanganyabhigamayanti sarvayatnaihi. So with his grace, we have completed 4 chapters with again borrowed 5 minutes extra. But the story of Garuda will continue in another 9 chapters. So we'll see next week what is happening, where it is going. And it's very interesting to know our history is like this. Probably for all of us, it was first time that we heard all this. Let's end today's session. Join next week again. August first week, I'm not there. And in November, last week onwards, I'll be there. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate. Om Shanti Shanti Shanti. Harihi Om Shri Gurubhyo Namaha. Harihi Om Shri Krishnarpanamastu. Hari Om everyone. Thank you for joining. Hari Om Rashaji. Thank you. Thank you. Hari Om, thank you. Namaste ji. Namaste ji. Thank you. Shakti.